श्रीसुमध्वविजयः द्वितीयः सर्गः। विज्ञानभानुमतिकालबलेन लीने दुर्भाष्य सन्तमस सन्ततितो जनेन्दे मार्गात्सतां स्खलति खिन्नहृदो मुकुन्दं देवाच्चतुर्मुखमुखाः शरणं प्रजग्मुः। नातः कलौ त्रियुगहूतिरनुद्बुभूषुः ब्रह्माणमप्यनवतारमनाजिदिक्षुः सर्वज्ञमन्यमनवेक्ष सकार्यवीर्यं स्मेराननो भुवनजीवनमाबभाषे। वेदान्तमार्गपरिमार्गणदीनदूनाः दैवीः प्रजाविशरणाः करुणापदं नः आनन्दयेः सुमुखभूषितभूविभागो रूपान्तरेण मम सद्गुणनिर्णयेन। आदेशमौलिमणिमुज्जलवर्णमेनं बद्धाञ्जलिर्मरो धनर्घ्यमदत्तमूर्ध्ना हारावलीमिव वृथा विबुधेन्द्रयाञ्चां बिभ्रन्निजाननु जिघृक्षुरवातितीर्षत्। कालः स एव समवर्तत नाम यावत् चिन्ताकुलं विविधसाधुकुलं बभूव। वेदान्तसन्ततकृतान्तरसं न विद्मः श्रेयो लभेमहि कथं नु वयं बतेति। तत्प्रीतये रजतपीठपुरादिवासी देवो विवेशपुरुषं शुभसूचनाय प्राप्ते महाय महिताय महाजनौघे कोलाहलेन सुकुतूहलिनी प्रवृत्ते। आविष्टवान् कुशलं पुरुषं प्रकृत्या प्रत्याययन्निजजनान्नितराम नृत्यत् उत्तुङ्गकेतुशिखरे स कृताङ्गहारो रङ्गान्तरे नट इवाखिल विस्मयात्मा। आभाष्यश्रोत्रजनतां शपथानुविद्धम् उच्चरितं वचनमुद्धतदूर्बभाषे उत्पतश्यते जगति विश्वजननीनवृत्तिः विश्वज्ञ एव भगवान् चिरादिहेति। सद्वीपवारिनिधि सप्तकभूतधात्र्य मध्येऽपि कर्मभुवि भारतानामखण्डे काले कलौ सुविमलान्वय लब्धजन्मा सन्मध्यगेह कुलमौलि मणिर्द्विजोऽभूत्। वेदाद्रिसद्रजतपीठपुरेश्वराभ्यां ग्रामो विभूषिततरः शिवरूप्यनामा हेमाद्रिराजविभुराजदिलावृताभः तस्या भवद्गुरुगुणः खलु मूलभूमिः। रामादिवेशितहरिस्वश्रोमौलिमाला राजद्विमानगिरिशोभितमद्युवासः क्षेत्रं स पाजकपदं त्रिकुलैककेतुः कं यद्ददाति सततं खलु विश्वपाजात्। अर्थं कमप्यनवमं पुरुषार्थहेतुं पुंसां प्रदातुमुचितामुचितस्वरूपां कन्यां सुवर्णलसितामिव वेदविद्यां जग्राह विप्र वृषभप्रतिपादितां सः। रेमेच्चयोपनिषदेव महाविवेको भक्तैव शुद्धकरणः परमश्रितालं मिथ्याभिमानरहितः पर एव मुक्त्या स्वानन्दसन्ततिकृता स तया द्विजेन्द्रः। तस्य प्रभोच्चरणयोः कुलदेवतायाः भक्तिं बबन्ध निजधर्मरतः स धीरः। विज्ञातभारतपुराणमहारहस्यं यं भट्ट इत्यभिवदन्ति जना विनीतं। गोविन्दसुन्दरकथासुधया सनृणाम् आनन्दयन्न किल केवलमिन्द्रियाणि किन्तु प्रभो रजतपीठपुरे पदाब्जं श्रीवल्लभस्य भजतामपि दैवतानाम्। इत्थं हरेर्गुणकथासुधया सुतृप्तो नैर्गुण्यवादिषु जनेष्वपि साग्रहेषु तत्त्वेशकालचलधीरति संशयालुः धीमान् धिया श्रवणशोधितया प्रदध्यौ। त्राताय एव नरकात् स हि पुत्रनामा मुख्यावनं न सुलभं पुरुषादपूर्णात् तस्मात् समस्तविधपत्यमवद्यहीनं विद्याकराकृतिलभेमहि कैरुपायैः। पूर्वेऽपि कर्दमपराशरपाण्डुमुख्याः यत्सेवया गुणगणाढ्यमपत्यमापुः तं पूर्णसद्गुणतनुं करुणामृताब्धिं नारायणं कुलपतिं शरणं व्रजेम। इत्थं विचिन्त्य स विचिन्त्यमनन्यबन्धुः प्रेष्ठप्रदं रजतपीठपुरादिवासं भक्त्या भवाब्धिभयभङ्गदया शुभात्मा भेजे भुजङ्गशयनं द्विषडब्दकालं। पत्न्या समं भगवतः स भजन् पदाब्जं भोगान् लघूनपि पुनर्लघयाञ्चकार दान्तं स्वयं च हृदयं दमयाञ्चकार
स्वच्छं च देहमधिकं विमलीचकार तीव्रैः पयोवृतमुखैर्विविधैर्वृताग्रैर्जायापतिगुणगणार्णवपुत्रकामौ सम्पूर्णपूरुषमतोषयतां नितान्तं देवेरिताविव पुरादिति कशप्पौ तौ नाथस्य भूरि करुणासुदयाभिषिक्तौ श्रीश्रीधरप्रततिसारशरीरयष्टि भूरिवृतप्रभवदिव्यसुकान्तिमन्तौ तौ देहशुद्धिमतिमात्रमथालभेताम् कान्तादृतौ समुचितेत बभारगर्भं सा भू सुरेन्द्रदुहिता जगतां सुखाय अच्छाम्बरेव रजनी परिपूरिता सा भाविन्यपास्ततमसं विदुमाद्यपक्षात् तं पूर्वपक्षसितबिम्बमिव प्रवृद्धं यावद् द्विजेन्द्रवनिता शुशवेत्र तावत् अंशेन वायुरवतीर्य स रूप्यपीठे विष्णुं प्रणम्य भवनं प्रययौ तदीयम् सम्पूर्णलक्षणचनं नवराजमान द्वारान्तरं परमसुन्दरमन्दिरं तत् राजेव सत्पुरवरं भुवनादिराजो निष्कासयन् परमसौ भगवान् विवेश सन्तुष्यतां सकलसन्निकरैरसद्भिः खिद्येत वायुरयमाविरभूतपृथिव्याम् आख्यन्नीतिव सुरदुन्दुभिमन्द्रनादः प्राश्रावी कौतुकवशैर्य मानवैश्च नाथं निषेव्य भवनानतिदूरमाप्तः प्राज्ञो महप्रकृतदुन्दुभिनादपूर्वात् पुत्रोद्भवश्रवणतो महदाप्यसौख्यं ज्ञानं परोक्षपदमप्यमतेष्टहेतुम् आविश्य वेश्म निजनन्दनमिन्दुवक्त्रं भूयोऽभिनन्द्य स मुकुन्ददयां प्रवन्द्य जातस्य तस्य गुणजातवाहस्य जात कर्मादिकर्मनिवहं विदधेषु कर्म ज्ञानार्थमेव यदबोधसुदेव एषः यद्वासुदेवपदभक्तिरतः सदासौ तद्वासुदेवपदमन्ववदन् सुरेन्द्राः तातेन यन्निगदितं सुतनामकर्त्रा पातुं पयांसि शिशवे किल गोप्रदोऽस्मै पूर्वालयः स्वसुतसूनुतया प्रजातः निर्वाणहेतुमनभिष्टपरात्मविद्यां दानं ध्रुवं फलति पात्रगुणानुकूल्यात् अत्रस्तमेव सततं परिपुल्लचक्षुः कान्त्या विडम्बितनवेन्दुजगत्यनर्घ्यं तत्पुत्ररत्नमुपगृह्य कदाचिदाप्तः स्वस्वामिने बुध उपायनमार्पयत्सः नत्वा हरिं रजतपीठपुरादिवासं बालस्य सम्पदमनापदमर्तयित्वा साकं स्वतेन परिवारजनान्वितोऽसौ प्रायान्निशीतसमये निजमेव धाम दोषेयुषां सममनेन वनेति भीमे तत्क्रीडितग्रह इहैकतमं तुतोद उद्वान्तरक्तमवलोक्य तमभ्यदायी केनाप्यहो न शिशुतुत्कतमेष इत्थम् आविश्य पूरुषमुवाच महाग्रहोऽसौ अस्मद्विहारसमयोपगतान् समस्तान् यच्चक्तिगुप्तिरहितानलमस्मि हन्तुं लोकेश्वर स बत बालतमः किलेति स्तन्येन बालुमनुतोष्य मुहुः स्वदाम्नो माता कदाचन ययौ विरहासहापि विश्वस्य विश्वपरिपालकपालनाय कन्यां निजामनुगुणां किल भीरुरेषा सा बालकं प्ररुदितं परिसान्त्वयन्ती मुग्धाक्षरेण वचसानुनिनाय मुग्धा माता तात सुमुखेति पुनः प्ररोदिः माता तनोति रुचितं त्वरितं तवेति रोदे क्रिया समविहारत एव वृत्ते पौतश्च मातरि चिरादपि नागतायां जग्राह बालमत चैक्षत मातृमार्गं सापि क्रिया समविहारत एव बाला कर्तव्यमौढ्यमभिपद्य निरूप्य सातं प्राभोजयत् खलु कुलित्तकुलं प्रपक्वं शीतं पयोऽपि सततं परिपाययन्ति यस्योष्णरोगमतिवेलमशङ्कताम्बा नूनं पिपासुरतिरोदिति हन्तबालो दिङ्मां दयाविरहितां परकृत्यशक्ताम् इत्याकुला गृहमुपेत्य तदा प्रसन्नं पूर्णोदरं सुतमवैक्षत विप्रपत्नी पृष्ट्वावगम्य सकलं च ततः प्रवृत्तं यूनां च दुःसहमिदं शिशुनोपभुक्तम् इत्थं विचिन्त्य तनया बहुभर्त्सयन्त्या भीतं तयानुकुपितं मनसानुतप्तम् आरोग्यशालिनी तथापि पुरेव पुत्रे विस्मेरतामुपजगाम जनन्यमुष्य यस्य त्रिलोकजननी जननी विषेऽपि पीतेन विस्मयवाप समस्तशक्तेः
स्तन्यं मुहुः किल ददौ जननी गृहीत्वा क्षेमाय तं किल ददज्जनको जजाप अन्यो जनोऽपि किल लालयति स्म किन्तु सर्वोऽपि तन्मुखसुहासरसायनोत्कः देवादिसद्भिरनुपालितयादरेण देव्यात्मनेव विलसत्पदया नितान्तम् अव्यक्तया प्रथमतो वदनस्य वाण्या शालीन एव भुवनार्चितया विजह्वरे प्राग्निं कणं स्वयमतस्थितिमेष चक्रे पश्चाद्गतिं परिचयेन किल क्रमेण विश्वस्य चेष्टितमहो यदनुग्रहेण सर्वं तदस्य पवनस्य विडम्बनं हि पुच्छान्तमत्यमवलम्ब्य कदाचिदेशः प्रातौर्वजादरजत एव निजर्षभस्य प्रायात् प्रियस्य सहसा स्वजनैरदृष्टः नानावनेषु चरतश्चरतस्तृणानि उत्तुङ्गशृङ्गलसितस्य महिष्टमूर्तेः पादावृता वनितलस्य सुरन्त्रकस्य आश्रित्य तस्य शुभेवयवैकदेशं बालो दिवाकर इवोदयपर्वतस्य लीलां करोति नु गृहान्तरगोऽनुबालः कूपान्तरेणुपतितः प्रकृतिस्वतन्त्रः इत्थं विचिन्त्य स मुहुः स्वजनो विमृग्य हन्तानवीक्षतनयं हृदि तापमाप बालस्य बालपरिलम्बनगोचरं तत् वश्वश्यतापि वचनं वनगोचरोक्तं यत् सायमैक्षत जनः शिशुमाव्रजन्तम् एकाब्दतं वृषभकालकृतावलम्बं चिन्तामणीन्द्रमिव चिन्तितदं दरिद्रो विज्ञानमार्गमिव विष्णुपरं मुमुक्षुः नष्टं च नन्दनमिति स्वजनोश्च लब्ध्वा नातस्य तस्य तमनुग्रहमेव मेने लीलावसानसमये सहसा कदाचित् आर्यो मुनाभ्यवहृतिं प्रति चोद्यमानः रोद्यशनोऽस्ति धनिको वृषविक्रयीति प्रोवाच नन्दनमुखेन्दुमवीक्ष्य लीलाकरेण करेण सुकोमलेन बीजान्तराणि किल कानिचिदाशु तस्मै स्मित्वार्भकोऽभिमतनिष्कपदे यदाधात् आदत्ततानि धनिको बहुमानपूर्वम् लब्धं सुतादिति वदन् द्विजपुङ्गवेन कालान्तरे निजधने प्रतिदित्सितेऽपि साक्षादमानवनवाक्कृतितः स लेभे बीजच्चलेन पुरुषार्थमहो विशिष्टं वासुदेवमिह वासुदेवता सत्कलामभिनन्दतं जनः वासुदेवमिति वासुदेवसन्नामकं विविधलीलमर्भकम् इति विहरति मह्यां विष्णुदासेऽपि गूढे समजनी सुजनानां चित्तमानन्दपूर्णम् उदयति घनमालालीनभानौ च भानौ ननु जननयनाब्जैर्लभ्यतेऽलं विकासः इति श्रीमत्सुमध्वविजये महाकाव्ये आनन्दाङ्के द्वितीयः सर्गः आदितश्लोकाः।